अथ श्री हनुमान अष्टोत्तर शतनाम स्तोत्रम्। आञ्जनेयो महावीरो हनुमान् मारुतात्मजः तत्त्वज्ञानप्रदः सीता देवी मुद्राप्रदायकः अशोकवनिकाच्छेत्ता सर्वमायाविभञ्जनः सर्वबन्धविमोक्ता च रक्ष्यो विध्वंसकारकः परविद्यापरिहारः परशौर्यविनाशनः परमन्त्रनिराकर्ता परयन्त्रप्रभेदकः सर्वग्रहविनाशी च भीमसेन सहायकृत् सर्वदुःखहरः सर्वलोकचारी मनोजवः पारिजातद्रुमूलस्थः सर्वमन्त्रस्वरूपवान् सर्वतन्त्रस्वरूपी च सर्वयन्त्रात्मकस्तथा कपीश्वरो महाकायः सर्वरोगहरः प्रभुः बलसिद्धिकरः सर्वविद्यासम्पत्प्रदायकः कपिसेनानायकश्च भविष्यच्चतुराननः कुमारब्रह्मचारी च रत्नकुण्डलदीप्तिमान् सच्चलद्वालसन्नद्धः लम्बमानसिखोज्ज्वलः गन्धर्वविद्यातत्त्वज्ञो महाबलपराक्रमः कारागृहविमोक्ता च शृङ्खलाबन्धमोचकः सागरोत्तारकः प्राज्ञो रामदूतः प्रतापवान् वानरः केसरीसुतः सीताशोकनिवारकः अञ्जनागर्भसम्भूतो बालार्कसदृशाननः विभीषणप्रियकरो दशग्रीवकुलान्तकः लक्ष्मणप्राणदाता च वज्रकायो महाद्युतिः चिरञ्जीवी रामभक्तो दैत्यकार्यविघातकः अक्षहन्ता काञ्चनाभः पञ्चवक्त्रो महातपः लङ्किणीभञ्जनः श्रीमान् सिंहिकाप्राणभञ्जनः गन्धमादनशैलस्थो लङ्कापुरविदाहकः सुग्रीवसचिवो धीरः शूरो दैत्यकुलान्तकः सुरार्चितो महातेजा रामचूडामणिप्रदः कामरूपी पिङ्गलाक्षो वार्धिमैनाकपूजितः कबलीकृतमार्तण्ड मण्डलो विजितेन्द्रियः रामसुग्रीवसन्धाता महिरावणमर्दनः स्फटिकाभो वागधीशो नवव्याकृतिपण्डितः चतुर्बाहुर्दीनबन्धुर्महात्मा भक्तवत्सलः सञ्जीवननगाहर्ता सुचिरवाग्मी दृढव्रतः कालनेमिप्रमथनो हरिमर्कटमर्कटः दान्तः शान्तः प्रसन्नात्मा सत्कण्ठमदापहृत् योगी रामकथालोलः सीतान्वेषणपण्डितः वज्रदष्ट्रो वज्रनखो रुद्रवीर्यसमुद्भवः इन्द्रजित्प्रहितामोघ ब्रह्मास्त्रविनिवारकः पार्थध्वजाग्रसंवासी सर्पञ्जरभेदकः दशबाहुर्लोकपूज्यो जाम्बवत्प्रीतिवर्धनः सीतासमेत श्रीराम पादसेवाधुरन्धरः। इत्येवं श्रीहनुमतो नाम्नाम् अष्टोत्तरं शतं यः पठेत् शृणुयान्नित्यं सर्वान् कामान्मवाप्नुयात्। आञ्जनेयो महावीरो हनुमान् मारुतात्मजः तत्त्वज्ञानप्रदः सीता देवी मुद्राप्रदायकः अशोकवनिकाच्छेत्ता। सर्वमायाविभञ्जनः सर्वबन्धविमोक्ता च रक्ष्यो विध्वंसकारकः परविद्यापरिहारः परशौर्यविनाशनः परमन्त्रनिराकर्ता परयन्त्रप्रभेदकः सर्वग्रहविनाशी च भीमसेन सहायकृत् सर्वदुःखहरः सर्वलोकचारी मनोजवः पारिजातद्रुमूलस्थः सर्वमन्त्रस्वरूपवान् सर्वतन्त्रस्वरूपी च सर्वयन्त्रात्मकस्तथा कपीश्वरो महाकायः सर्वरोगहरः प्रभुः बलसिद्धिकरः सर्व विद्यासम्पत्प्रदायकः कपिसेनानायकश्च भविष्यच्चतुराननः कुमारब्रह्मचारी च रत्नकुण्डलदीप्तिमान् सच्चलद्वालसन्नद्धः लम्बमानसिखोज्ज्वलः गन्धर्वविद्यातत्त्वज्ञो महाबलपराक्रमः कारागृहविमोक्ता च शृङ्खलाबन्धमोचकः सागरोत्तारकः प्राज्ञो रामदूतः प्रतापवान् वानरः केसरीसुतः सीताशोकनिवारकः अञ्जनागर्भसम्भूतो बालार्कसदृशाननः विभीषणप्रियकरो दशग्रीवकुलान्तकः लक्ष्मणप्राणदाता च वज्रकायो महाद्युतिः चिरञ्जीवी रामभक्तो दैत्यकार्यविघातकः अक्षहन्ता काञ्चनाभः पञ्चवक्त्रो महातपः लङ्किणीभञ्जनः श्रीमान् सिंहिकाप्राणभञ्जनः गन्धमादनशैलस्थो लङ्कापुरविदाहकः सुग्रीवसचिवो धीरः शूरो दैत्यकुलान्तकः सुरार्चितो महातेजा रामचूडामणिप्रदः कामरूपी पिङ्गलाक्षो वार्धिमैनाकपूजितः कबलीकृतमार्तण्ड मण्डलो विजितेन्द्रियः रामसुग्रीवसन्धाता महिरावणमर्दनः स्फटिकाभो वागधीशो नवव्याकृतिपण्डितः चतुर्बाहुर्दीनबन्धुर्महात्मा भक्तवत्सलः सञ्जीवननगाहर्ता सुचिरवाग्मी दृढव्रतः कालनेमिप्रमथनो हरिमर्कटमर्कटः दान्तः शान्तः प्रसन्नात्मा सत्कण्ठमदापहृत् योगी रामकथालोलः सीतान्वेषणपण्डितः वज्रदष्ट्रो वज्रनखो रुद्रवीर्यसमुद्भवः इन्द्रजित्प्रहितामोघः ब्रह्मास्त्रविनिवारकः पार्थध्वजाग्रसंवासी सर्पञ्जरभेदकः दशबाहुर्लोकपूज्यो जाम्बवत्प्रीतिवर्धनः सीतासमेत श्रीराम पादसेवाधुरन्धरः। इत्येवं श्रीहनुमतो नाम्नाम् अष्टोत्तरं शतं यः पठेत् शृणुयान्नित्यं सर्वान् कामान्मवाप्नुयात्। आञ्जनेयो महावीरो हनुमान् मारुतात्मजः तत्त्वज्ञानप्रदः सीता देवी मुद्राप्रदायकः अशोकवनिकाच्छेत्ता सर्वमायाविभञ्जनः सर्वबन्धविमोक्ता च रक्ष्यो विध्वंसकारकः परविद्यापरिहारः परशौर्यविनाशनः परमन्त्रनिराकर्ता परयन्त्रप्रभेदकः सर्वग्रहविनाशी च। भीमसेनसहायकृत्। सर्वदुःखहरः सर्वलोकचारी मनोजवः। पारिजातद्रुमूलस्थः सर्वमन्त्रस्वरूपवान्। सर्वतन्त्रस्वरूपी च सर्वयन्त्रात्मकस्तथा। कपीश्वरो महाकायः सर्वरोगहरः प्रभुः। बलसिद्धिकरः सर्वविद्यासम्पत्प्रदायकः। कपिसेनानायकश्च भविष्यच्चतुराननः। कुमारब्रह्मचारी च रत्नकुण्डलदीप्तिमान्। सच्चलद्वालसन्नद्धः लम्बमानसिखोज्ज्वलः। गन्धर्वविद्यातत्त्वज्ञो महाबलपराक्रमः। कारागृहविमोक्ता च शृङ्खलाबन्धमोचकः। सागरोत्तारकः प्राज्ञो रामदूतः प्रतापवान्। वानरः केसरीसुतः सीताशोकनिवारकः। अञ्जनागर्भसम्भूतो बालार्कसदृशाननः। विभीषणप्रियकरो दशग्रीवकुलान्तकः। लक्ष्मणप्राणदाता च वज्रकायो महाद्युतिः। चिरञ्जीवी रामभक्तो दैत्यकार्यविघातकः। अक्षहन्ता काञ्चनाभः पञ्चवक्त्रो महातपः। लङ्किणीभञ्जनः श्रीमान् सिंहिकाप्राणभञ्जनः। गन्धमादनशैलस्थो लङ्कापुरविदाहकः। सुग्रीवसचिवो धीरः शूरो दैत्यकुलान्तकः। सुरार्चितो महातेजा रामचूडामणिप्रदः। कामरूपी पिङ्गलाक्षो वार्धिमैनाकपूजितः। कबलीकृतमार्तण्ड मण्डलो विजितेन्द्रियः। रामसुग्रीवसन्धाता महिरावणमर्दनः। स्फटिकाभो वागधीशो नवव्याकृतिपण्डितः। चतुर्बाहुर्दीनबन्धुर्महात्मा भक्तवत्सलः। सञ्जीवननगाहर्ता सुचिरवाग्मी दृढव्रतः। कालनेमिप्रमथनो हरिमर्कटमर्कटः। दान्तः शान्तः प्रसन्नात्मा सत्कण्ठमदापहृत्। योगी रामकथालोलः सीतान्वेषणपण्डितः। वज्रदष्ट्रो वज्रनखो रुद्रवीर्यसमुद्भवः। इन्द्रजित्प्रहितामोघः ब्रह्मास्त्रविनिवारकः। पार्थध्वजाग्रसंवासी सर्पञ्जरभेदकः। दशबाहुर्लोकपूज्यो जाम्बवत्प्रीतिवर्धनः। सीतासमेत श्रीराम पादसेवाधुरन्धरः। इत्येवं श्रीहनुमतो नाम्नाम् अष्टोत्तरं शतं यः पठेत् शृणुयान्नित्यं सर्वान् कामान्मवाप्नुयात्। आञ्जनेयो महावीरो हनुमान् मारुतात्मजः। तत्त्वज्ञानप्रदः सीता देवी मुद्राप्रदायकः। अशोकवनिकाच्छेत्ता सर्वमायाविभञ्जनः। सर्वबन्धविमोक्ता च रक्ष्यो विध्वंसकारकः। परविद्यापरिहारः परशौर्यविनाशनः। परमन्त्रनिराकर्ता परयन्त्रप्रभेदकः। सर्वग्रहविनाशी च भीमसेनसहायकृत्। सर्वदुःखहरः सर्वलोकचारी मनोजवः। पारिजातद्रुमूलस्थः सर्वमन्त्रस्वरूपवान्। सर्वतन्त्रस्वरूपी च सर्वयन्त्रात्मकस्तथा। कपीश्वरो महाकायः। सर्वरोगहरः प्रभुः बलसिद्धिकरः सर्व विद्यासम्पत्प्रदायकः कपिसेनानायकश्च भविष्यच्चतुराननः। कुमारब्रह्मचारी च रत्नकुण्डलदीप्तिमान् सच्चलद्वालसन्नद्धः लम्बमानसिखोज्ज्वलः गन्धर्वविद्यातत्त्वज्ञो महाबलपराक्रमः। कारागृहविमोक्ता च शृङ्खलाबन्धमोचकः सागरोत्तारकः प्राज्ञो रामदूतः प्रतापवान् वानरः केसरीसुतः सीताशोकनिवारकः अञ्जनागर्भसम्भूतो बालार्कसदृशाननः। विभीषणप्रियकरो दशग्रीवकुलान्तकः लक्ष्मणप्राणदाता च वज्रकायो महाद्युतिः चिरञ्जीवी रामभक्तो दैत्यकार्यविघातकः अक्षहन्ता काञ्चनाभः पञ्चवक्त्रो महातपः। लङ्किणीभञ्जनः श्रीमान् सिंहिका प्राणभञ्जनः गन्धमादनशैलस्थो लङ्कापुरविदाहकः सुग्रीवसचिवो धीरः शूरो दैत्यकुलान्तकः सुरार्चितो महातेजा रामचूडामणिप्रदः। कामरूपी पिङ्गलाक्षो वार्धिमैनाकपूजितः कबलीकृतमार्तण्ड मण्डलो विजितेन्द्रियः रामसुग्रीवसन्धाता महिरावणमर्दनः स्फटिकाभो वागधीशो नवव्याकृतिपण्डितः चतुर्बाहुर्दीनबन्धुर्महात्मा भक्तवत्सलः सञ्जीवननगाहर्ता शुचिर्वाग्मी दृढव्रतः कालनेमिप्रमथनो हरिमर्कटमर्कटः दान्तः शान्तः प्रसन्नात्मा सत्कण्ठमदापहृत् योगी रामकथालोलः सीतान्वेषणपण्डितः वज्रदष्ट्रो वज्रनखो रुद्रवीर्यसमुद्भवः इन्द्रजित्प्रहितामोघ ब्रह्मास्त्रविनिवारकः पार्थध्वजाग्रसंवासी सर्पञ्जरभेदकः दशबाहुर्लोकपूज्यो जाम्बवत्प्रीतिवर्धनः सीतासमेत श्रीराम पादसेवाधुरन्धरः। इत्येवं श्रीहनुमतो नाम्नाम् अष्टोत्तरं शतं यः पठेत् शृणुयान्नित्यं सर्वान् कामान्मवाप्नुयात्। आञ्जनेयो महावीरो हनुमान् मारुतात्मजः तत्त्वज्ञानप्रदः सीता देवी मुद्राप्रदायकः अशोकवनिकाच्छेत्ता सर्वमायाविभञ्जनः सर्वबन्धविमोक्ता च रक्ष्यो विध्वंसकारकः परविद्यापरिहारः परशौर्यविनाशनः परमन्त्रनिराकर्ता परयन्त्रप्रभेदकः सर्वग्रहविनाशी च भीमसेन सहायकृत् सर्वदुःखहरः सर्वलोकचारी मनोजवः पारिजातद्रुमूलस्थः सर्वमन्त्रस्वरूपवान् सर्वतन्त्रस्वरूपी च सर्वयन्त्रात्मकस्तथा कपीश्वरो महाकायः सर्वरोगहरः प्रभुः बलसिद्धिकरः सर्व विद्यासम्पत्प्रदायकः कपिसेनानायकश्च भविष्यच्चतुराननः। कुमारब्रह्मचारी च रत्नकुण्डलदीप्तिमान् सच्चलद्वालसन्नद्धः लम्बमानसिखोज्ज्वलः। गन्धर्वविद्यातत्त्वज्ञो महाबलपराक्रमः। कारागृहविमोक्ता च शृङ्खलाबन्धमोचकः। सागरोत्तारकः प्राज्ञो रामदूतः प्रतापवान्। वानरः केसरीसुतः सीताशोकनिवारकः। अञ्जनागर्भसम्भूतो बालार्कसदृशाननः। विभीषणप्रियकरो दशग्रीवकुलान्तकः। लक्ष्मणप्राणदाता च वज्रकायो महाद्युतिः। चिरञ्जीवी रामभक्तो दैत्यकार्यविघातकः। अक्षहन्ता काञ्चनाभः पञ्चवक्त्रो महातपः। लङ्किणीभञ्जनः श्रीमान् सिंहिकाप्राणभञ्जनः। गन्धमादनशैलस्थो लङ्कापुरविदाहकः। सुग्रीवसचिवो धीरः शूरो दैत्यकुलान्तकः। सुरार्चितो महातेजा रामचूडामणिप्रदः। कामरूपी पिङ्गलाक्षो वार्धिमैनाकपूजितः। कबलीकृतमार्तण्ड मण्डलो विजितेन्द्रियः। रामसुग्रीवसन्धाता महिरावणमर्दनः। स्फटिकाभो वागधीशो नवव्याकृतिपण्डितः। चतुर्बाहुर्दीनबन्धुर्महात्मा भक्तवत्सलः। सञ्जीवननगाहर्ता शुचिर्वाग्मी दृढव्रतः। कालनेमिप्रमथनो हरिमर्कटमर्कटः। दान्तः शान्तः प्रसन्नात्मा सत्कण्ठमदापहृत्। योगी रामकथालोलः सीतान्वेषणपण्डितः। वज्रदष्ट्रो वज्रनखो रुद्रवीर्यसमुद्भवः। इन्द्रजित्प्रहितामोघ ब्रह्मास्त्रविनिवारकः। पार्थध्वजाग्रसंवासी सर्पञ्जरभेदकः। दशबाहुर्लोकपूज्यो जाम्बवत्प्रीतिवर्धनः। सीतासमेत श्रीराम पादसेवाधुरन्धरः। इत्येवं श्रीहनुमतो नाम्नाम् अष्टोत्तरं शतं यः पठेत् शृणुयान्नित्यं सर्वान् कामान्मवाप्नुयात्। आञ्जनेयो महावीरो हनुमान् मारुतात्मजः। तत्त्वज्ञानप्रदः सीता देवी मुद्राप्रदायकः। अशोकवनिकाच्छेत्ता सर्वमायाविभञ्जनः। सर्वबन्धविमोक्ता च रक्ष्यो विध्वंसकारकः। परविद्यापरिहारः परशौर्यविनाशनः। परमन्त्रनिराकर्ता परयन्त्रप्रभेदकः। सर्वग्रहविनाशी च भीमसेनसहायकृत्। सर्वदुःखहरः सर्वलोकचारी मनोजवः। पारिजातद्रुमूलस्थः सर्वमन्त्रस्वरूपवान्। सर्वतन्त्रस्वरूपी च सर्वयन्त्रात्मकस्तथा। कपीश्वरो महाकायः सर्वरोगहरः प्रभुः। बलसिद्धिकरः सर्वविद्यासम्पत्प्रदायकः। कपिसेनानायकश्च भविष्यच्चतुराननः। कुमारब्रह्मचारी च रत्नकुण्डलदीप्तिमान्। सच्चलद्वालसन्नद्धः लम्बमानसिखोज्ज्वलः। गन्धर्वविद्यातत्त्वज्ञो महाबलपराक्रमः। कारागृहविमोक्ता च शृङ्खलाबन्धमोचकः। सागरोत्तारकः प्राज्ञो रामदूतः प्रतापवान्। वानरः केसरीसुतः। सीताशोकनिवारकः। अञ्जनागर्भसम्भूतो बालार्कसदृशाननः। विभीषणप्रियकरो दशग्रीवकुलान्तकः। लक्ष्मणप्राणदाता च वज्रकायो महाद्युतिः। चिरञ्जीवी रामभक्तो दैत्यकार्यविघातकः। अक्षहन्ता काञ्चनाभः पञ्चवक्त्रो महातपः। लङ्किणीभञ्जनः श्रीमान् सिंहिकाप्राणभञ्जनः। गन्धमादनशैलस्थो लङ्कापुरविदाहकः। सुग्रीवसचिवो धीरः शूरो दैत्यकुलान्तकः। सुरार्चितो महातेजा रामचूडामणिप्रदः। कामरूपी पिङ्गलाक्षो वार्धिमैनाकपूजितः। कबलीकृतमार्तण्ड मण्डलो विजितेन्द्रियः। रामसुग्रीवसन्धाता महिरावणमर्दनः। स्फटिकाभो वागधीशो नवव्याकृतिपण्डितः। चतुर्बाहुर्दीनबन्धुर्महात्मा भक्तवत्सलः। सञ्जीवननगाहर्ता सुचिरवाग्मी दृढव्रतः। कालनेमिप्रमथनो हरिमर्कटमर्कटः। दान्तः शान्तः प्रसन्नात्मा सत्कण्ठमदापहृत्। योगी रामकथालोलः सीतान्वेषणपण्डितः। वज्रदष्ट्रो वज्रनखो रुद्रवीर्यसमुद्भवः। इन्द्रजित्प्रहितामोघ ब्रह्मास्त्रविनिवारकः। पार्थध्वजाग्रसंवासी सर्पञ्जरभेदकः। दशबाहुर्लोकपूज्यो जाम्बवत्प्रीतिवर्धनः। सीतासमेत श्रीराम पादसेवाधुरन्धरः। इत्येवं श्रीहनुमतो नाम्नाम् अष्टोत्तरं शतं यः पठेत् शृणुयान्नित्यं सर्वान् कामान्मवाप्नुयात्। आञ्जनेयो महावीरो हनुमान् मारुतात्मजः। तत्त्वज्ञानप्रदः सीता देवी मुद्राप्रदायकः। अशोकवनिकाच्छेत्ता सर्वमायाविभञ्जनः। सर्वबन्धविमोक्ता च रक्ष्यो विध्वंसकारकः। परविद्यापरिहारः परशौर्यविनाशनः। परमन्त्रनिराकर्ता परयन्त्रप्रभेदकः। सर्वग्रहविनाशी च भीमसेनसहायकृत्। सर्वदुःखहरः सर्वलोकचारी मनोजवः। पारिजातद्रुमूलस्थः सर्वमन्त्रस्वरूपवान्। सर्वतन्त्रस्वरूपी च सर्वयन्त्रात्मकस्तथा। कपीश्वरो महाकायः सर्वरोगहरः प्रभुः। बलसिद्धिकरः सर्वविद्यासम्पत्प्रदायकः। कपिसेनानायकश्च भविष्यच्चतुराननः। कुमारब्रह्मचारी च रत्नकुण्डलदीप्तिमान्। सच्चलद्वालसन्नद्धः लम्बमानसिखोज्ज्वलः। गन्धर्वविद्यातत्त्वज्ञो महाबलपराक्रमः। कारागृहविमोक्ता च शृङ्खलाबन्धमोचकः। सागरोत्तारकः प्राज्ञो रामदूतः प्रतापवान्। वानरः केसरीसुतः सीताशोकनिवारकः। अञ्जनागर्भसम्भूतो बालार्कसदृशाननः। विभीषणप्रियकरो दशग्रीवकुलान्तकः। लक्ष्मणप्राणदाता च वज्रकायो महाद्युतिः। चिरञ्जीवी रामभक्तो दैत्यकार्यविघातकः। अक्षहन्ता काञ्चनाभः पञ्चवक्त्रो महातपः। लङ्किणीभञ्जनः श्रीमान् सिंहिकाप्राणभञ्जनः। गन्धमादनशैलस्थो लङ्कापुरविदाहकः। सुग्रीवसचिवो धीरः शूरो दैत्यकुलान्तकः। सुरार्चितो महातेजा रामचूडामणिप्रदः। कामरूपी पिङ्गलाक्षो वार्धिमैनाकपूजितः। कबलीकृतमार्तण्ड मण्डलो विजितेन्द्रियः। रामसुग्रीवसन्धाता महिरावणमर्दनः। स्फटिकाभो वागधीशो नवव्याकृतिपण्डितः। चतुर्बाहुर्दीनबन्धुर्महात्मा भक्तवत्सलः। सञ्जीवननगाहर्ता सुचिरवाग्मी दृढव्रतः। कालनेमिप्रमथनो हरिमर्कटमर्कटः। दान्तः शान्तः प्रसन्नात्मा सत्कण्ठमदापहृत्। योगी रामकथालोलः सीतान्वेषणपण्डितः। वज्रदष्ट्रो वज्रनखो रुद्रवीर्यसमुद्भवः। इन्द्रजित्प्रहितामोघ ब्रह्मास्त्रविनिवारकः। पार्थध्वजाग्रसंवासी सर्पञ्जरभेदकः। दशबाहुर्लोकपूज्यो जाम्बवत्प्रीतिवर्धनः। सीतासमेत श्रीराम पादसेवाधुरन्धरः। इत्येवं श्रीहनुमतो नाम्नाम् अष्टोत्तरं शतं यः पठेत् शृणुयान्नित्यं सर्वान् कामान्मवाप्नुयात्। आञ्जनेयो महावीरो हनुमान् मारुतात्मजः। तत्त्वज्ञानप्रदः सीता देवी मुद्राप्रदायकः। अशोकवनिकाच्छेत्ता सर्वमायाविभञ्जनः। सर्वबन्धविमोक्ता च रक्ष्यो विध्वंसकारकः। परविद्यापरिहारः परशौर्यविनाशनः। परमन्त्रनिराकर्ता परयन्त्रप्रभेदकः। सर्वग्रहविनाशी च भीमसेनसहायकृत्। सर्वदुःखहरः सर्वलोकचारी मनोजवः। पारिजातद्रुमूलस्थः सर्वमन्त्रस्वरूपवान्। सर्वतन्त्रस्वरूपी च सर्वयन्त्रात्मकस्तथा। कपीश्वरो महाकायः सर्वरोगहरः प्रभुः। बलसिद्धिकरः सर्वविद्यासम्पत्प्रदायकः। कपिसेनानायकश्च भविष्यच्चतुराननः। कुमारब्रह्मचारी च रत्नकुण्डलदीप्तिमान्। सच्चलद्वालसन्नद्धः लम्बमानसिखोज्ज्वलः। गन्धर्वविद्यातत्त्वज्ञो महाबलपराक्रमः। कारागृहविमोक्ता च शृङ्खलाबन्धमोचकः। सागरोत्तारकः प्राज्ञो रामदूतः प्रतापवान्। वानरः केसरीसुतः सीताशोकनिवारकः। अञ्जनागर्भसम्भूतो बालार्कसदृशाननः। विभीषणप्रियकरो दशग्रीवकुलान्तकः। लक्ष्मणप्राणदाता च वज्रकायो महाद्युतिः। चिरञ्जीवी रामभक्तो दैत्यकार्यविघातकः। अक्षहन्ता काञ्चनाभः पञ्चवक्त्रो महातपः। लङ्किणीभञ्जनः श्रीमान् सिंहिकाप्राणभञ्जनः। गन्धमादनशैलस्थो लङ्कापुरविदाहकः। सुग्रीवसचिवो धीरः। शूरो दैत्यकुलान्तकः। सुरार्चितो महातेजा रामचूडामणिप्रदः। कामरूपी पिङ्गलाक्षो वार्धिमैनाकपूजितः। कबलीकृतमार्तण्ड मण्डलो विजितेन्द्रियः। रामसुग्रीवसन्धाता महिरावणमर्दनः। स्फटिकाभो वागधीशो नवव्याकृतिपण्डितः। चतुर्बाहुर्दीनबन्धुर्महात्मा भक्तवत्सलः। सञ्जीवननगाहर्ता शुचिर्वाग्मी दृढव्रतः। कालनेमिप्रमथनो हरिमर्कटमर्कटः। दान्तः शान्तः प्रसन्नात्मा सत्कण्ठमदापहृत्। योगी रामकथालोलः सीतान्वेषणपण्डितः। वज्रदष्ट्रो वज्रनखो रुद्रवीर्यसमुद्भवः। इन्द्रजित्प्रहितामोघ ब्रह्मास्त्रविनिवारकः। पार्थध्वजाग्रसंवासी सर्पञ्जरभेदकः। दशबाहुर्लोकपूज्यो जाम्बवत्प्रीतिवर्धनः। सीतासमेत श्रीराम पादसेवाधुरन्धरः। इत्येवं श्रीहनुमतो नाम्नाम् अष्टोत्तरं शतं यः पठेत् शृणुयान्नित्यं सर्वान् कामान्मवाप्नुयात्। आञ्जनेयो महावीरो हनुमान् मारुतात्मजः। तत्त्वज्ञानप्रदः सीता देवी मुद्राप्रदायकः। अशोकवनिकाच्छेत्ता सर्वमायाविभञ्जनः। सर्वबन्धविमोक्ता च रक्ष्यो विध्वंसकारकः। परविद्यापरिहारः परशौर्यविनाशनः। परमन्त्रनिराकर्ता परयन्त्रप्रभेदकः। सर्वग्रहविनाशी च भीमसेनसहायकृत्। सर्वदुःखहरः सर्वलोकचारी मनोजवः। पारिजातद्रुमूलस्थः सर्वमन्त्रस्वरूपवान्। सर्वतन्त्रस्वरूपी च सर्वयन्त्रात्मकस्तथा। कपीश्वरो महाकायः सर्वरोगहरः प्रभुः। बलसिद्धिकरः सर्वविद्यासम्पत्प्रदायकः। कपिसेनानायकश्च भविष्यच्चतुराननः। कुमारब्रह्मचारी च रत्नकुण्डलदीप्तिमान्। सच्चलद्वालसन्नद्धः लम्बमानसिखोज्ज्वलः। गन्धर्वविद्यातत्त्वज्ञो महाबलपराक्रमः। कारागृहविमोक्ता च शृङ्खलाबन्धमोचकः। सागरोत्तारकः प्राज्ञो रामदूतः प्रतापवान्। वानरः केसरीसुतः सीताशोकनिवारकः। अञ्जनागर्भसम्भूतो बालार्कसदृशाननः। विभीषणप्रियकरो दशग्रीवकुलान्तकः। लक्ष्मणप्राणदाता च वज्रकायो महाद्युतिः। चिरञ्जीवी रामभक्तो दैत्यकार्यविघातकः। अक्षहन्ता काञ्चनाभः पञ्चवक्त्रो महातपः। लङ्किणीभञ्जनः श्रीमान् सिंहिकाप्राणभञ्जनः। गन्धमादनशैलस्थो लङ्कापुरविदाहकः। सुग्रीवसचिवो धीरः शूरो दैत्यकुलान्तकः। सुरार्चितो महातेजा रामचूडामणिप्रदः। कामरूपी पिङ्गलाक्षो वार्धिमैनाकपूजितः। कबलीकृतमार्तण्ड मण्डलो विजितेन्द्रियः। रामसुग्रीवसन्धाता। महिरावणमर्दनः। स्फटिकाभो वागधीशो नवव्याकृतिपण्डितः। चतुर्बाहुर्दीनबन्धुर्महात्मा भक्तवत्सलः। सञ्जीवननगाहर्ता शुचिर्वाग्मी दृढव्रतः। कालनेमिप्रमथनो हरिमर्कटमर्कटः। दान्तः शान्तः प्रसन्नात्मा सत्कण्ठमदापहृत्। योगी रामकथालोलः सीतान्वेषणपण्डितः। वज्रदष्ट्रो वज्रनखो रुद्रवीर्यसमुद्भवः। इन्द्रजित्प्रहितामोघ ब्रह्मास्त्रविनिवारकः। पार्थध्वजाग्रसंवासी सर्पञ्जरभेदकः। दशबाहुर्लोकपूज्यो जाम्बवत्प्रीतिवर्धनः। सीतासमेत श्रीराम पादसेवाधुरन्धरः। इत्येवं श्रीहनुमतो नाम्नाम् अष्टोत्तरं शतं यः पठेत् शृणुयात् नित्यं सर्वान् कामान्मवाप्नुयात्। आञ्जनेयो महावीरो हनुमान् मारुतात्मजः। तत्त्वज्ञानप्रदः सीता देवी मुद्राप्रदायकः। अशोकवनिकाच्छेत्ता सर्वमायाविभञ्जनः। सर्वबन्धविमोक्ता च रक्ष्यो विध्वंसकारकः। परविद्यापरिहारः परशौर्यविनाशनः। परमन्त्रनिराकर्ता परयन्त्रप्रभेदकः। सर्वग्रहविनाशी च भीमसेनसहायकृत्। सर्वदुःखहरः सर्वलोकचारी मनोजवः। पारिजातद्रुमूलस्थः सर्वमन्त्रस्वरूपवान्। सर्वतन्त्रस्वरूपी च सर्वयन्त्रात्मकस्तथा। कपीश्वरो महाकायः सर्वरोगहरः प्रभुः। बलसिद्धिकरः सर्वविद्यासम्पत्प्रदायकः। कपिसेनानायकश्च भविष्यच्चतुराननः। कुमारब्रह्मचारी च रत्नकुण्डलदीप्तिमान्। सच्चलद्वालसन्नद्धः लम्बमानसिखोज्ज्वलः। गन्धर्वविद्यातत्त्वज्ञो महाबलपराक्रमः। कारागृहविमोक्ता च शृङ्खलाबन्धमोचकः। सागरोत्तारकः प्राज्ञो रामदूतः प्रतापवान्। वानरः केसरीसुतः सीताशोकनिवारकः। अञ्जनागर्भसम्भूतो बालार्कसदृशाननः। विभीषणप्रियकरो दशग्रीवकुलान्तकः। लक्ष्मणप्राणदाता च वज्रकायो महाद्युतिः। चिरञ्जीवी रामभक्तो दैत्यकार्यविघातकः। अक्षहन्ता काञ्चनाभः पञ्चवक्त्रो महातपः। लङ्किणीभञ्जनः श्रीमान् सिंहिकाप्राणभञ्जनः। गन्धमादनशैलस्थो लङ्कापुरविदाहकः। सुग्रीवसचिवो धीरः शूरो दैत्यकुलान्तकः। सुरार्चितो महातेजा रामचूडामणिप्रदः। कामरूपी पिङ्गलाक्षो वार्धिमैनाकपूजितः। कबलीकृतमार्तण्ड मण्डलो विजितेन्द्रियः। रामसुग्रीवसन्धाता महिरावणमर्दनः। स्फटिकाभो वागधीशो नवव्याकृतिपण्डितः। चतुर्बाहुर्दीनबन्धुर्महात्मा भक्तवत्सलः। सञ्जीवननगाहर्ता शुचिर्वाग्मी दृढव्रतः। कालनेमिप्रमथनो हरिमर्कटमर्कटः। दान्तः शान्तः प्रसन्नात्मा सत्कण्ठमदापहृत्। योगी रामकथालोलः सीतान्वेषणपण्डितः। वज्रदष्ट्रो वज्रनखो रुद्रवीर्यसमुद्भवः। इन्द्रजित्प्रहितामोघ ब्रह्मास्त्रविनिवारकः। पार्थध्वजाग्रसंवासी सर्पञ्जरभेदकः। दशबाहुर्लोकपूज्यो जाम्बवत्प्रीतिवर्धनः। सीतासमेत श्रीराम पादसेवाधुरन्धरः। इत्येवं श्रीहनुमतो नाम्नाम् अष्टोत्तरं शतं यः पठेत् शृणुयान्नित्यं सर्वान् कामान्मवाप्नुयात्। आञ्जनेयो महावीरो हनुमान् मारुतात्मजः। तत्त्वज्ञानप्रदः सीता देवी मुद्राप्रदायकः। अशोकवनिकाच्छेत्ता सर्वमायाविभञ्जनः। सर्वबन्धविमोक्ता च रक्ष्यो विध्वंसकारकः। परविद्यापरिहारः परशौर्यविनाशनः। परमन्त्रनिराकर्ता परयन्त्रप्रभेदकः। सर्वग्रहविनाशी च भीमसेन सहायकृत्। सर्वदुःखहरः सर्वलोकचारी मनोजवः। पारिजातद्रुमूलस्थः सर्वमन्त्रस्वरूपवान्। सर्वतन्त्रस्वरूपी च सर्वयन्त्रात्मकस्तथा। कपीश्वरो महाकायः सर्वरोगहरः प्रभुः। बलसिद्धिकरः सर्वविद्यासम्पत्प्रदायकः। कपिसेनानायकश्च भविष्यच्चतुराननः। कुमारब्रह्मचारी च रत्नकुण्डलदीप्तिमान्। सच्चलद्वालसन्नद्धः लम्बमानसिखोज्ज्वलः। गन्धर्वविद्यातत्त्वज्ञो महाबलपराक्रमः। कारागृहविमोक्ता च शृङ्खलाबन्धमोचकः। सागरोत्तारकः प्राज्ञो रामदूतः प्रतापवान्। वानरः केसरीसुतः सीताशोकनिवारकः। अञ्जनागर्भसम्भूतो बालार्कसदृशाननः। विभीषणप्रियकरो दशग्रीवकुलान्तकः। लक्ष्मणप्राणदाता च वज्रकायो महाद्युतिः। चिरञ्जीवी रामभक्तो दैत्यकार्यविघातकः। अक्षहन्ता काञ्चनाभः पञ्चवक्त्रो महातपः। लङ्किणीभञ्जनः श्रीमान् सिंहिकाप्राणभञ्जनः। गन्धमादनशैलस्थो लङ्कापुरविदाहकः। सुग्रीवसचिवो धीरः शूरो दैत्यकुलान्तकः। सुरार्चितो महातेजा रामचूडामणिप्रदः। कामरूपी पिङ्गलाक्षो वार्धिमैनाकपूजितः। कबलीकृतमार्तण्ड मण्डलो विजितेन्द्रियः। रामसुग्रीवसन्धाता महिरावणमर्दनः। स्फटिकाभो वागधीशो नवव्याकृतिपण्डितः। चतुर्बाहुर्दीनबन्धुर्महात्मा भक्तवत्सलः। सञ्जीवननगाहर्ता शुचिर्वाग्मी दृढव्रतः। कालनेमिप्रमथनो हरिमर्कटमर्कटः। दान्तः शान्तः प्रसन्नात्मा सत्कण्ठमदापहृत्। योगी रामकथालोलः सीतान्वेषणपण्डितः। वज्रदष्ट्रो वज्रनखो रुद्रवीर्यसमुद्भवः। इन्द्रजित्प्रहितामोघ ब्रह्मास्त्रविनिवारकः पार्थध्वजाग्रसंवासी सर्पञ्जरभेदकः दशबाहुर्लोकपूज्यो जाम्बवत्प्रीतिवर्धनः सीतासमेत श्रीराम पादसेवाधुरन्धरः। इत्येवं श्रीहनुमतो नाम्नाम् अष्टोत्तरं शतं यः पठेत् शृणुयान्नित्यं सर्वान् कामान्मवाप्नुयात्।